श्रीगुरुभ्यो नमः तत्सत् हणानां त्वा गणपतिगं हवामहे कविं कविनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः श्रीन्नूतिभिः सीदसादनं श्रीमहागणपतये नमः ॐ एकदन्तं महाकायं लम्बोधरं गजाननं विघ्नविनाशकं देवं हिरम्बं प्रणमम्यहम् ॐ गुरुर्ब्रह्मा महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः ॐ सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरीनारायणी नमस्तु ते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनि गुणाश्रये गुणमये नारायणि नमोस्तु शरनागतदीनार्तपरित्राणपरायणे सर्वस्यार्ति हरे देवि नारायणी नमोस्तु ते दुर्गा शिवा का दुर्गाशीवाक्षमाधातृ स्वाहा स्वधनमस्तु ते महिषग्निमहामाये चामुण्डे मुण्डमालिनी विजयं विजय देवी नमोस्तुते काली काली महाकाली काली के पाप हारिणी धर्म काम प्रदे देवी नारायणी अथ का ध्यानम् ओ विद्युत्कान्तिसमानाभदन्तपङ्क्तिवलाकिनें नमामि तं विश्वमातं मुण्डमालावली रम्यं मुक्तकेशिं दिगम्बरां लोलजिह्ोररावां मारक्

मृतहस्तसहस्रैस्तु क्रीतकञ्चिंहसन्मुखीं शृकद्वयगलद्रक्तधारविस्फुरिताननां खड्गमुण्डबरभीतिशंशोभितचतुर्भुजां दन्तुरङ्परमङ्नित्यं रक्तमण्डितविक्रहाम् शिवप्रेतसमारूढं महाकालपरिस्थितां वामपादंशवरिदिदक्षिणे लुकलञ्चितां कोटिसूर्यप्रतिकाशं समस्तभुवनज्वलं विद्युत्पुञ्जसमानाभोज्वल जटविराजिताम् निभं देवं स्फटिकाचलविक्रहं दिगम्बरं महाघोरं चन्द्रार्कपरिमण्डितं नानालङ्कारभूषाढ्यं भास्वत्स्वर्णतनूरुः योगनि धरं शम्भुं स्मेरन्सरोरुहं विपरीतरताशक्तां महाकालनसन्ततम् अशेषब्रह्माण्डभाण्डप्रकाशितमहोज्ज्वलां शिवाभिर्घोरराभाभिर्वेष्टितां प्रलयोदिताम् कोटिकोटिशरत् चन्द्रन्यकृतानखमण्डलां सुधापूर्णशीर्षहस्तयोगिनीभिर्विराजिताम् आरक्तमुखमद्याभिर्ममर्ताभिर्मगां च वै घोररूपैर्महानाद्वैश्चण्डतापैश्च भैरवैः गृहीतशवकङ्कालजयशब्दपरायणै नृत्यद्भिर्वादनपरैरनिषञ्चदिगम्बरैः श्मशानालय मध्यस्थं ब्रह्मद्युपनिषेविताम् हो अथा कालिका कवचम ओम नारद वाच कालिकाया महाविद्या कथ्यतां महती प्रभो किमे तस्य फलं देवा किमे तन्नमोहनं भवेत केन पायेन समरेत्राणमेव दशङ्कर ईश्वर उवाच त्रिकाले गोपितं कली कलिकाले च प्रकाशितं कालिदिगम्बरीदेवीजगन्मोहनकारिणी तच्छ्रीणुष्वमुनिश्रेष्ठत्रैलक्यमोहन अस्य कालभैरवृषिरनुष्टुप्छन्दः स्मशानकाली देवता सर्वत्र मोहने विनियोगः ऐं ह्रीं हूं ह्रः स्वाहाविवादे पातु मां सदा क्लीं का देवता वै सभामध्यजयप्रदा ह्रीं ह्रीं शत्रुं मारय मारय क्रीं क्लीं त्रैल ्यं वशमानय ह्रीं श्रीं क्रीं मां रक्षा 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 विवादे राजगेहे च द्वाविंशत्यक्षरापरा ब्रह्मराक्षसविताल सर्वत्र रक्ष मां सदा कवचैर्वर्जितं यत्र तत् मां पातु कालिका सर्वत्र रक्ष मां पातु देवी ममाग्रस्वरूपिणी इत्येतत् परमं मोहं भवद्भाग्यप्रकाशितं सदा यस्तु पठेद्वापि त्रैलक्यं वशमानयेत् इदं कवचमज्ञत्वा पूजयेद्विरकामिनीं सर्वदासमहाव्याधिपीडितोऽनत्र संशयः अल्पायुः स भवेद्रोगी कथितं तव धारणं कवचस्यास्य भूर्जपत्रविशेषतः समंत्रकवचं धृत्वा इच्छा प्रजायते शुक्लाष्टम्यं लिखेन मंत्री धारयत् स्वर्णपत्रके कवचस्यास्य महात्म्यं नालं वक्तुं महामुने शिखायां धारयेद् योगी फलार्थी दक्षिणे भुजे इदं कल्पद्रुमं देव तव स्नेहत्प्रकाश्यते गोपनीयं प्रयत्नेन पाठयच्च महामुने विष्णुरुवाच इत्येवं कवचं नित्यं महालक्ष्मीः प्रपठ्यताम् अवश्यं वशमायाति त्रैलक् ्यङ्क्ते चराचरं शिवेन कथितं पूर्वं नारदे च फलप्सिते तत्पाठा नारदेनापि मोहितं च चराचरम् इति योगिनीतन्त्रे कालिकाकवचं समाप्तम् तत्सत् त्सो यदक्षरं परिभ्रष्टं मात्रहीनञ्च यद्भवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादात् महेश्वरि ओ